हरणाय जगदिताय ज्योतिर्मयाय परमेशोचनाय मंदेह दैत्यबुगर्व सूर्याय तीव्रकिय नमो नमस्ते छायाप्रियाय मणिकुण्डलमण्डिताय पुरोत्तमाय सरसिरुहबाम्भवाय सौवर्णरत्नमकुटाय विकर्तनाय सूर्याय तीव्रकिरणाय नमो नमस्ते ्यावधूदयपणं कजशपदाय गौरीशपनं कज भवाच्युतविग्रहाय लोके क्षणाय तपनाय दिवाकराय सूर्याय कीरकिरणाय नमो नमस्ते सताश्वबद्दशकटाय ग्रहाधिपाय रक्ताम्बराय शरणागतवत्सलाय जाम्बूनदाम्बुजकराय दिनेश्वराय सूर्याय तीव्रकिरण भारद तोया पहाय करुनागरायधामिताय सूर्या तीव्र किरणा नमो नमस्ते इति श्रीमहाभक्ताण्डसशस्तोत्रम्